समक्षे एका लघुनाटिकां प्रस्तोष्मि। तस्य शीर्षका क्रीडा स्पर्धा अस्ति। यूयं कुत्र गच्छत्? वयं विद्यालयं गच्छामः। तत्र क्रीडा स्पर्धा सन्ति। वयं तत्र खेलिष्यामः। किं कर्मा केवलं बालकेभ्यः एव सन्ति? नहीं, बालिकापि खेलिष्यन्ति। किं यूयं सर्वे एकस्मिन् दले स्तः अथवा पृथक् पृथक् दले? तत्र बालिका बालका च मिलित्वा खेलिष्यन्ति। आं, बैडमिंटन क्रीडायां मम सहभागिनी जूली अस्ति। एतत् कबड्डी क्रिकेटं पादकन्दुकं हस्तकन्दुकं चतुरङ्ग आदि स्पर्धा खेलिष्यन्ति। धन्यवादः।